ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ಮೈ ಫುಡ್ ಆ್ಯಂಡ್ ಸ್ಪಿರಿಚುಯಾಲಿಟಿ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ಸ್ನೇಹಿತರೆ ಓಂ ನಮ ಶಿವಾಯ ಎಲ್ಲರಿಗೂ ಕಾರ್ತಿಕ ಮಾಸದ ಶುಭಾಶಯಗಳು ಸ್ನೇಹಿತರೆ ಇವತ್ತು ನಾನೊಂದು ತುಂಬ ಶಕ್ತಿಶಾಲಿಯಾದಂಥ ಶಿವರಕ್ಷಾ ಸ್ತೋತ್ರವನ್ನು ಹೇಳ್ಕೊಡ್ತೀನಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಈಗ ಕಾರ್ತಿಕ ಮಾಸದಲ್ಲಿ ಹೇಳ್ಕೊರಿ ಪ್ರತಿದಿನ ಹೇಳ್ಕೊಂಡಿರೋದ್ರೂ ಭಾಳ ಅಂದ್ರೆ ಭಾಳ ಚಲೋ ಪರಮಾತ್ಮ ನಮ್ಗೆ ಎಲ್ಲ ಆರೋಗ್ಯವೇ ಆಯುಷ್ಯವನ್ನು ಕೊಟ್ಟು ಸದಾ ನಮ್ಮ ರಕ್ಷಣೆಯಾಗಿ ನಿಲ್ತಾನ ಆ ಮೃತ್ಯುಂಜಯ ಮಹಾದೇವ ಹಾಗಾಗಿ ಎಲ್ಲರೂ ತಪ್ಪದೇ ಹೇಳೋಕ್ಕೆ ಪ್ರಯತ್ನ ಮಾಡ್ರಿ ಇಲ್ಲ ಅಂದ್ರೆ ಕೇಳಿ ಆ ಶಿವನ ಕೃಪೆಗೆ ಪಾತ್ರ ಆಗ್ರಿ ಬರ್ರಿ ಸ್ತೋತ್ರ ಯಾವ ಥರ ಐತೆ ಅಂತ ನೋಡೋಣ ಜಯ ಶಿವರಕ್ಷಾ ಸ್ತೋತ್ರ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य यज्ञवल्क्ये ऋषिः श्रीसदाशिवो देवता अनुष्टप्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोधारं चतुर्वर्गस्य साधनम् गौरीविनायकूपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दश भुजम् शिवरक्षां पटे नरः गङ्गाधरः शिरः पातु फालामर्ध्यन्दुशेखरः नयनी मदनध्वंसी कर्णं सर्पविभूषणः घ्राणं पातु पुरारातिः मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिं व्याघ्राजिनाम्बरः शक्तिनी पातु दीनार्तशरणागतवत्सलः ऊरू पातु जानुनी जगदीश्वरः जङ्गे पातु जगत्कर्ता गुल्फौ पातु गणाधिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदा शिवः एतां शिवबलोऽप्येतां रक्षां यः सुकृति पठेत् स भक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् गृहभूतापिशाचाद्यः त्रैलोक्ये विचरन्ति दूराधासु फलायन्ते शिवनामाभिरक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्या बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमाम् नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो यज्ञवल्क्या तथा लिखत् इति श्रीयज्ञवल्क्यप्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु थ्याङ्क्स् फर् वाचिङ्ग् स्नेहरे एल् नमस्कारः मे इ वीडियो सिनि थ्याङ्क्यू सो मच्